ॐ श्रीगणेशाय नमः। अथ श्री सर्वरोगनाशक श्रीसूर्य स्तवराज स्तोत्र विनियोगः। ॐ श्रीसूर्यस्तवराजस्तोत्रस्य वसिष्ठऋषिः, अनुष्टुप्छन्दः, श्रीसूर्यो देवता, सर्वपापक्षयपूर्वक सर्वरोगोपशमनार्थे पाठे विनियोगः। ऋष्यादिन्यासः। श्रीवसिष्ठऋषये नमः शिरसि, अनुष्टुप्छन्दसे नमः मुखे, श्रीसूर्यदेवाय नमः हृदि, सर्वपापक्षयपूर्वक सर्वरोगोपशमनार्थे पाठे विनियोगाय नमः अञ्जलौ। ध्यानम्। ॐ रथस्थं चिन्तयेद्भानुं द्विभुजं रक्तवाससे दाडिमी पुष्पसङ्कासं पद्मादिभिः अलङ्कृताम्। ॐ विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुग्रहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपनः तापनः चैव शुचिः सप्ताश्ववाहनः गभस्तिहस्तो ब्रध्नश्च सर्वदेव नमस्कृतः। 21 इत्येष स्तव इष्टः सदा मम। श्रीः आरोग्यकरः चैव धनवृद्धियशस्करः स्तवराज इति ख्यातः त्रिषु लोकेषु विश्रुतः। यः एतेन महाबाहो द्वे सन्ध्ये स्तिमितोदये स्तौति मां प्रणतो भूत्वा सर्वपापैः प्रमुच्यते। कायिकं वाचिकं चैव मानसं यच्च दुष्कृतम् एकजप्येन तत्सर्वं प्रणश्यति ममाग्रतः। एकजप्यश्च होमश्च सन्ध्योपासनमेव च बलिमन्त्रोऽर्घ्यमन्त्रश्च धूपमन्त्रस्तथैव च अन्नप्रदाने स्नाने च प्रणिपातिप्रदक्षिणे पूजितोऽयं महामन्त्रः सर्वव्याधिहरः शुभः। एवम् उक्त्वा तु भगवान् भास्करो जगदीश्वरः आमन्त्र्य कृष्णतनयं तत्रैवान्तरधीयत। साम्बोऽपि स्तवराजेन स्तुत्वा सप्ताश्ववाहनः पूतात्मा नीरुजः श्रीमान् तस्माद् रोगाद् विमुक्तवान्। विकर्तन विवस्वान् मार्तण्ड भास्कर रविः लोकप्रकाशकः श्रीमान् लोकचक्षुः ग्रहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन तापन शुचि सप्ताश्ववाहन गभस्तिहस्त ब्रह्मा सर्वदेव नमस्कृत। अस्य श्री भगवत्सूर्यस्तोत्रमहामन्त्रस्य अगस्त्य ऋषिः, अनुष्टुप्छन्दः, श्रीसूर्यनारायणो देवता, सूं बीजा, ह्रीं शक्तिः, यं कीलकं, सूर्यप्रसादसिद्ध्यर्थे जपे विनियोगः। आदित्याय अङ्गुष्ठाभ्यां नमः, अकार्य तर्जनीभ्यां नमः, दिवाकराय मध्यमाभ्यां नमः, प्रभाकराय अनामिकाभ्यां नमः, सहस्रकिरणाय कनिष्ठिकाभ्यां नमः, मार्तण्डाय करतलकरपृष्ठाभ्यां नमः। आदित्याय हृदयाय नमः। अर्काय शिरसे स्वाहा। दिवाकराय शिखायै वखट्। प्रभाकराय कवचाय हों। सहस्रकिरणाय नेत्रत्रयाय वौखट्। मार्तण्डाय अस्त्राय फट्। भूर्भुवः स्वरोमिति दिग्बन्धः। ध्यानं ध्याये सूर्यमनन्तशक्तिकिरणं तेजोमयं भास्वरं भक्तानाम् अभयप्रदं दिनकरं ज्योतिर्मयं शङ्करम् आदित्यं जगदीशमच्युतमजं त्रैलोक्यचूडामणिं भक्ताभीष्टवरप्रदं दिनमणिं मार्तण्डमाद्यं शुभं। ब्रह्मा विष्णुश्च रुद्रश्च ईश्वरश्च सदाशिवः पञ्चब्रह्ममयाकाराः येन जाता नमामि तं। कालात्मा सर्वभूतात्मा वेदात्मा विश्वतोमुखः जन्ममृत्युजराव्याधि संसारभयनाशनः। ब्रह्मस्वरूप उदये मध्याह्ने तु सदाशिवः अस्तकाले स्वयं विष्णुस्त्रयीमूर्तिर्दिवाकरः। एकचक्रो रथो यस्य दिव्यः कनकभूषितः सोऽयं भवतु नः प्रीतः पद्महस्तो दिवाकरः। सकलेशाय सूर्याय सर्वज्ञाय नमो नमः। क्षयापस्मारगुल्मादि व्याधिहन्त्रे नमो नमः। सर्वज्वरहरं चैव सर्वरोगनिवारणं स्तोत्रमेतच्छिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पञ्चमं तु सहस्रांशु षष्ठं त्रैलोक्यलोचनः सप्तमं हरिदश्वश्च अष्टमं च विभावसुः। नवमं दिनकरं प्रोक्तो दशमं द्वादशात्मकः एकादशं त्रयोमूर्तिः द्वादशं सूर्य एव च। श्रीसूर्यदेवार्पणमस्तु। ॐ रथस्थं चिन्तयेद्भानुं द्विभुजं रक्तवाससे दाडिमी पुष्पसङ्काशं पद्मादिभिः अलङ्कृताम्। ॐ विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुग्रहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपनः तापनः चैव शुचिः सप्ताश्ववाहनः गभस्तिहस्तो ब्रध्नश्च सर्वदेव नमस्कृतः। 21 इत्येष स्तव इष्टः सदा मम। श्रीः आरोग्यकरः चैव धनवृद्धियशस्करः स्तवराज इति ख्यातः त्रिषु लोकेषु विश्रुतः। यः एतेन महाबाहो द्वे सन्ध्ये स्तिमितोदये स्तौति मां प्रणतो भूत्वा सर्वपापैः प्रमुच्यते। कायिकं वाचिकं चैव मानसं यच्च दुष्कृतम् एकजप्येन तत्सर्वं प्रणश्यति ममाग्रतः। एकजप्यश्च होमश्च सन्ध्योपासनमेव च बलिमन्त्रोऽर्घ्यमन्त्रश्च धूपमन्त्रस्तथैव च अन्नप्रदाने स्नाने च प्रणिपाति प्रदक्षिणे पूजितोऽयं महामन्त्रः। सर्वव्याधिहरः शुभः। एवम् उक्त्वा तु भगवान् भास्करो जगदीश्वरः आमन्त्र्य कृष्णतनयं तत्रैवान्तरधीयत। साम्बोऽपि स्तवराजेन स्तुत्वा सप्ताश्ववाहनः पूतात्मा नीरुजः श्रीमान् तस्माद् रोगाद् विमुक्तवान्। विकर्तन विवस्वान् मार्तण्डभास्कर रविः लोकप्रकाशकः श्रीमान् लोकचक्षुः ग्रहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन तापन शुचि सप्ताश्ववाहन गभस्तिहस्त ब्रह्मा सर्वदेव नमस्कृत। अस्य श्री भगवत्सूर्यस्तोत्रमहामन्त्रस्य अगस्त्य ऋषिः, अनुष्टुप् छन्दः, श्रीसूर्यनारायणो देवता, सूं बीजं, ह्रीं शक्तिः, यं कीलकं, सूर्यप्रसादसिद्ध्यर्थे जपे विनियोगः। आदित्याय अङ्गुष्ठाभ्यां नमः। अकार्य तर्जनीभ्यां नमः। दिवाकराय मध्यमाभ्यां नमः। प्रभाकराय अनामिकाभ्यां नमः। सहस्रकिरणाय कनिष्ठिकाभ्यां नमः। मार्तण्डाय करतलकरपृष्ठाभ्यां नमः। आदित्याय हृदयाय नमः। अर्काय शिरसे स्वाहा। दिवाकराय शिखायै वखट्। प्रभाकराय कवचाय हुं। सहस्रकिरणाय नेत्रत्रयाय वौखट्। मार्तण्डाय अस्त्राय फट्। भूर्भुवः स्वरोमिति दिग्बन्धः। ध्यानं। ध्याये सूर्यमनन्तशक्तिकिरणं तेजोमयं भास्वरं भक्तानाम् अभयप्रदं दिनकरं ज्योतिर्मयं शङ्करम् आदित्यं जगदीशमच्युतमजं त्रैलोक्यचूडामणिं भक्ताभीष्टवरप्रदं दिनमणिं मार्तण्डमाद्यं शुभं। ब्रह्मा विष्णुश्च रुद्रश्च ईश्वरश्च सदाशिवः पञ्चब्रह्ममयाकाराः येन जाता नमामि तं। कालात्मा सर्वभूतात्मा वेदात्मा विश्वतोमुखः जन्ममृत्युजराव्याधि संसारभयनाशनः। ब्रह्मस्वरूप उदये मध्याह्ने तु सदाशिवः अस्तकाले स्वयं विष्णुस्त्रयीमूर्तिर्दिवाकरः। एकचक्रो रथो यस्य दिव्यः कनकभूषितः सोऽयं भवतु नः प्रीतः पद्महस्तो दिवाकरः। सकलेशाय सूर्याय सर्वज्ञाय नमो नमः। क्षयापस्मारगुल्मादि व्याधिहन्त्रे नमो नमः। सर्वज्वरहरं चैव सर्वरोगनिवारणं स्तोत्रमेतच्छिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। आदित्यः प्रथमं नाम, द्वितीयं तु दिवाकरः, तृतीयं भास्करः प्रोक्तं, चतुर्थं तु प्रभाकरः, पञ्चमं तु सहस्रांशु, षष्ठं त्रैलोक्यलोचनः, सप्तमं हरिदश्वश्च, अष्टमं च विभावसुः। नवमं दिनकरं प्रोक्तो दशमं द्वादशात्मकः। एकादशं त्रयोमूर्तिः, द्वादशं सूर्य एव च। श्रीसूर्यदेवार्पणमस्तु। ॐ रथस्थं चिन्तयेद्भानुं द्विभुजं रक्तवाससे दाडिमी पुष्पसङ्काशं। पद्मादिभिः अलङ्कृताम्। ॐ विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुग्रहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपनः तापनः चैव शुचिः सप्ताश्ववाहनः गभस्तिहस्तो ब्रध्नश्च सर्वदेव नमस्कृतः। 21 इत्येष स्तव इष्टः सदा मम। श्रीः आरोग्यकरः चैव धनवृद्धियशस्करः स्तवराज इति ख्यातः त्रिषु लोकेषु विश्रुतः। यः एतेन महाबाहो द्वे सन्ध्ये स्तिमितोदये स्तौति मां प्रणतो भूत्वा सर्वपापैः प्रमुच्यते। कायिकं वाचिकं चैव मानसं यच्च दुष्कृतम् एकजप्येन तत्सर्वं प्रणश्यति ममाग्रतः। एकजप्यश्च होमश्च सन्ध्योपासनमेव च बलिमन्त्रोऽर्घ्यमन्त्रश्च धूपमन्त्रस्तथैव च अन्नप्रदाने स्नाने च प्रणिपाति प्रदक्षिणे पूजितोऽयं महामन्त्रः सर्वव्याधिहरः शुभः। एवम् उक्त्वा तु भगवान् भास्करो जगदीश्वरः आमन्त्र्य कृष्णतनयं तत्रैवान्तरधीयत। साम्बोऽपि स्तवराजेन स्तुत्वा सप्ताश्ववाहनः पूतात्मा नीरुजः श्रीमान् तस्माद् रोगाद् विमुक्तवान्। विकर्तन विवस्वान् मार्तण्ड भास्कर रविः लोकप्रकाशकः श्रीमान् लोकचक्षुः ग्रहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन तापन शुचि सप्ताश्ववाहन गभस्तिहस्त ब्रह्मा सर्वदेव नमस्कृत। अस्य श्री भगवत्सूर्यस्तोत्रमहामन्त्रस्य अगस्त्य ऋषिः, अनुष्टुप् छन्दः, श्रीसूर्यनारायणो देवता, सूं बीजं, ह्रीं शक्तिः, यं कीलकं, सूर्यप्रसादसिद्ध्यर्थे जपे विनियोगः। आदित्याय अङ्गुष्ठाभ्यां नमः। अकार्यतर्जनीभ्यां नमः। दिवाकराय मध्यमाभ्यां नमः। प्रभाकराय अनामिकाभ्यां नमः। सहस्रकिरणाय कनिष्ठिकाभ्यां नमः। मार्तण्डाय करतलकरपृष्ठाभ्यां नमः। आदित्याय हृदयाय नमः। अर्काय शिरसे स्वाहा। दिवाकराय शिखायै वखट्। प्रभाकराय कवचाय हुं। सहस्रकिरणाय नेत्रत्रयाय वौखट्। मार्तण्डाय अस्त्राय फट्। भूर्भुवः स्वरोमिति दिग्बन्धः। ध्यानं ध्याये सूर्यमनन्तशक्तिकिरणं तेजोमयं भास्वरं भक्तानाम् अभयप्रदं दिनकरं ज्योतिर्मयं शङ्करम् आदित्यं जगदीशमच्युतमजं त्रैलोक्यचूडामणिं भक्ताभीष्टवरप्रदं दिनमणिं मार्तण्डमाद्यं शुभं। ब्रह्मा विष्णुश्च रुद्रश्च ईश्वरश्च सदाशिवः पञ्चब्रह्ममयाकाराः येन जाता नमामि तं। कालात्मा सर्वभूतात्मा वेदात्मा विश्वतोमुखः जन्ममृत्युजराव्याधि संसारभयनाशनः। ब्रह्मस्वरूप उदये मध्याह्ने तु सदाशिवः। अस्तकाले स्वयं विष्णुस्त्रयीमूर्तिर्दिवाकरः। एकचक्रो रथो यस्य दिव्यः कनकभूषितः। सोऽयं भवतु नः प्रीतः पद्महस्तो दिवाकरः। सकलेशाय सूर्याय सर्वज्ञाय नमो नमः। क्षयापस्मारगुल्मादि व्याधिहन्त्रे नमो नमः। सर्वज्वरहरं चैव सर्वरोगनिवारणं स्तोत्रमेतच्छिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। आदित्यः प्रथमं नाम, द्वितीयं तु दिवाकरः, तृतीयं भास्करः प्रोक्तं, चतुर्थं तु प्रभाकरः, पञ्चमं तु सहस्रांशु, षष्ठं त्रैलोक्यलोचनः, सप्तमं हरिदश्वश्च, अष्टमं च विभावसुः। नवमं दिनकरं प्रोक्तो दशमं द्वादशात्मकः। एकादशं त्रयोमूर्तिः, द्वादशं सूर्य एव च। श्रीसूर्यदेवार्पणमस्तु। ॐ रथस्थं चिन्तयेद्भानुं द्विभुजं रक्तवाससे दाडिमी पुष्पसङ्काशं पद्मादिभिः अलङ्कृताम्। ॐ विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुग्रहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपनः तापनः चैव शुचिः सप्ताश्ववाहनः गभस्तिहस्तो ब्रध्नश्च सर्वदेव नमस्कृतः। 21 इत्येष स्तव इष्टः सदा मम। श्रीः आरोग्यकरः चैव धनवृद्धियशस्करः स्तवराज इति ख्यातः त्रिषु लोकेषु विश्रुतः। यः एतेन महाबाहो द्वे सन्ध्ये स्तिमितोदये स्तौति मां प्रणतो भूत्वा सर्वपापैः प्रमुच्यते। कायिकं वाचिकं चैव मानसं यच्च दुष्कृतम् एकजप्येन तत्सर्वं प्रणश्यति ममाग्रतः। एकजप्यश्च होमश्च सन्ध्योपासनमेव च बलिमन्त्रोऽर्घ्यमन्त्रश्च धूपमन्त्रस्तथैव च अन्नप्रदाने स्नाने च प्रणिपाति प्रदक्षिणे पूजितोऽयं महामन्त्रः सर्वव्याधिहरः शुभः। एवम् उक्त्वा तु भगवान् भास्करो जगदीश्वरः आमन्त्र्य कृष्णतनयं तत्रैवान्तरधीयत। साम्बोऽपि स्तवराजेन स्तुत्वा सप्ताश्ववाहनः पूतात्मा नीरुजः श्रीमान् तस्माद् रोगाद् विमुक्तवान्। विकर्तन विवस्वान् मार्तण्ड भास्कर रविः लोकप्रकाशकः श्रीमान् लोकचक्षुः ग्रहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन तापन शुचि सप्ताश्ववाहन गभस्तिहस्त ब्रह्मा सर्वदेव नमस्कृत। अस्य श्री भगवत्सूर्यस्तोत्रमहामन्त्रस्य अगस्त्य ऋषिः, अनुष्टुप् छन्दः, श्रीसूर्यनारायणो देवता, सूं बीजं, ह्रीं शक्तिः। यं कीलकं सूर्यप्रसादसिद्ध्यर्थे जपे विनियोगः। आदित्याय अङ्गुष्ठाभ्यां नमः। अकार्यतर्जनीभ्यां नमः। दिवाकराय मध्यमाभ्यां नमः। प्रभाकराय अनामिकाभ्यां नमः। सहस्रकिरणाय कनिष्ठिकाभ्यां नमः। मार्तण्डाय करतलकरपृष्ठाभ्यां नमः। आदित्याय हृदयाय नमः। अर्काय शिरसे स्वाहा। दिवाकराय शिखायै वखट्। प्रभाकराय कवचाय हुं। सहस्रकिरणाय नेत्रत्रयाय वौखट्। मार्तण्डाय अस्त्राय फट्। भूर्भुवः स्वरोमिति दिग्बन्धः। ध्यानं ध्याये सूर्यमनन्तशक्तिकिरणं तेजोमयं भास्वरं भक्तानाम् अभयप्रदं दिनकरं ज्योतिर्मयं शङ्करम् आदित्यं जगदीशमच्युतमजं त्रैलोक्यचूडामणिं भक्ताभीष्टवरप्रदं दिनमणिं मार्तण्डमाद्यं शुभं। ब्रह्मा विष्णुश्च रुद्रश्च ईश्वरश्च सदाशिवः पञ्चब्रह्ममयाकाराः येन जाता नमामि तं। कालात्मा सर्वभूतात्मा वेदात्मा विश्वतोमुखः जन्ममृत्युजराव्याधि संसारभयनाशनः। ब्रह्मस्वरूप उदये मध्याह्ने तु सदाशिवः अस्तकाले स्वयं विष्णुस्त्रयीमूर्तिर्दिवाकरः। एकचक्रो रथो यस्य दिव्यः कनकभूषितः सोऽयं भवतु नः प्रीतः पद्महस्तो दिवाकरः। सकलेशाय सूर्याय सर्वज्ञाय नमो नमः। क्षयापस्मारगुल्मादि व्याधिहन्त्रे नमो नमः। सर्वज्वरहरं चैव सर्वरोगनिवारणं स्तोत्रमेतच्छिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पञ्चमं तु सहस्रांशु षष्ठं त्रैलोक्यलोचनः सप्तमं हरिदश्वश्च अष्टमं च विभावसुः। नवमं दिनकरं प्रोक्तो दशमं द्वादशात्मकः एकादशं त्रयोमूर्तिः द्वादशं सूर्य एव च। श्रीसूर्यदेवार्पणमस्तु। ॐ रथस्थं चिन्तयेद्भानुं द्विभुजं रक्तवाससे दाडिमी पुष्पसङ्काशं पद्मादिभिः अलङ्कृताम्। ॐ विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुग्रहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपनः तापनः चैव शुचिः सप्ताश्ववाहनः गभस्तिहस्तो ब्रध्नश्च सर्वदेव नमस्कृतः। 21 इत्येष स्तव इष्टः सदा मम। श्रीः आरोग्यकरः चैव धनवृद्धियशस्करः स्तवराज इति ख्यातः त्रिषु लोकेषु विश्रुतः। यः एतेन महाबाहो द्वे सन्ध्ये स्तिमितोदये स्तौति मां प्रणतो भूत्वा सर्वपापैः प्रमुच्यते। कायिकं वाचिकं चैव मानसं यच्च दुष्कृतम्। एकजप्येन तत्सर्वं प्रणश्यति ममाग्रतः। एकजप्यश्च होमश्च सन्ध्योपासनमेव च बलिमन्त्रोऽर्घ्यमन्त्रश्च धूपमन्त्रस्तथैव च अन्नप्रदाने स्नाने च प्रणिपाति प्रदक्षिणे पूजितोऽयं महामन्त्रः सर्वव्याधिहरः शुभः। एवम् उक्त्वा तु भगवान् भास्करो जगदीश्वरः आमन्त्र्य कृष्णतनयं तत्रैवान्तरधीयत। साम्बोऽपि स्तवराजेन स्तुत्वा सप्ताश्ववाहनः पूतात्मा नीरुजः श्रीमान् तस्माद् रोगाद् विमुक्तवान्। विकर्तन विवस्वान् मार्तण्ड भास्कर रविः लोकप्रकाशकः श्रीमान् लोकचक्षुः ग्रहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन तापन शुचि सप्ताश्ववाहन गभस्तिहस्त ब्रह्मा सर्वदेव नमस्कृत। अस्य श्री भगवत्सूर्यस्तोत्रमहामन्त्रस्य अगस्त्य ऋषिः, अनुष्टुप् छन्दः, श्रीसूर्यनारायणो देवता, सूं बीजं, ह्रीं शक्तिः, यं कीलकं, सूर्यप्रसादसिद्ध्यर्थे जपे विनियोगः। आदित्याय अङ्गुष्ठाभ्यां नमः। अकार्य तर्जनीभ्यां नमः। दिवाकराय मध्यमाभ्यां नमः। प्रभाकराय अनामिकाभ्यां नमः। सहस्रकिरणाय कनिष्ठिकाभ्यां नमः। मार्तण्डाय करतलकरपृष्ठाभ्यां नमः। आदित्याय हृदयाय नमः। अर्काय शिरसे स्वाहा। दिवाकराय शिखायै वखट्। प्रभाकराय कवचाय हुं। सहस्रकिरणाय नेत्रत्रयाय वौखट्। मार्तण्डाय अस्त्राय फट्। भूर्भुवः स्वरोमिति दिग्बन्धः। ध्यानं। ध्याये सूर्यमनन्तशक्तिकिरणं तेजोमयं भास्वरं भक्तानाम् अभयप्रदं दिनकरं ज्योतिर्मयं शङ्करम् आदित्यं जगदीशमच्युतमजं त्रैलोक्यचूडामणिं भक्ताभीष्टवरप्रदं दिनमणिं मार्तण्डमाद्यं शुभं। ब्रह्मा विष्णुश्च रुद्रश्च ईश्वरश्च सदाशिवः पञ्चब्रह्ममयाकाराः येन जाता नमामि तं। कालात्मा सर्वभूतात्मा वेदात्मा विश्वतोमुखः जन्ममृत्युजराव्याधि संसारभयनाशनः। ब्रह्मस्वरूप उदये मध्याह्ने तु सदाशिवः अस्तकाले स्वयं विष्णुस्त्रयीमूर्तिर्दिवाकरः। एकचक्रो रथो यस्य दिव्यः कनकभूषितः सोऽयं भवतु नः प्रीतः पद्महस्तो दिवाकरः। सकलेशाय सूर्याय सर्वज्ञाय नमो नमः। क्षयापस्मारगुल्मादि व्याधिहन्त्रे नमो नमः। सर्वज्वरहरं चैव सर्वरोगनिवारणं स्तोत्रमेतच्छिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। आदित्यः प्रथमं नाम, द्वितीयं तु दिवाकरः, तृतीयं भास्करः प्रोक्तं, चतुर्थं तु प्रभाकरः, पञ्चमं तु सहस्रांशु, षष्ठं त्रैलोक्यलोचनः, सप्तमं हरिदश्वश्च अष्टमं च विभावसुः। नवमं दिनकरं प्रोक्तो दशमं द्वादशात्मकः। एकादशं त्रयो मूर्तिः द्वादशं सूर्य एव च। श्रीसूर्यदेवार्पणमस्तु। ॐ रथस्थं चिन्तयेद्भानुं द्विभुजं रक्तवाससे दाडिमी पुष्पसङ्कासं पद्मादिभिः अलङ्कृताम्। ॐ विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुग्रहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपनः तापनः चैव शुचिः सप्ताश्ववाहनः गभस्तिहस्तो ब्रध्नश्च सर्वदेव नमस्कृतः। 21 इत्येष स्तव इष्टः सदा मम। श्रीः आरोग्यकरः चैव धनवृद्धियशस्करः स्तवराज इति ख्यातः त्रिषु लोकेषु विश्रुतः। यः एतेन महाबाहो द्वे सन्ध्ये स्तिमितोदये स्तौति मां प्रणतो भूत्वा सर्वपापैः प्रमुच्यते। कायिकं वाचिकं चैव मानसं यच्च दुष्कृतम् एकजप्येन तत्सर्वं प्रणश्यति ममाग्रतः। एकजप्यश्च होमश्च सन्ध्योपासनमेव च बलिमन्त्रोऽर्घ्यमन्त्रश्च धूपमन्त्रस्तथैव च अन्नप्रदाने स्नाने च प्रणिपातिप्रदक्षिणे पूजितोऽयं महामन्त्रः सर्वव्याधिहरः शुभः। एवम् उक्त्वा तु भगवान् भास्करो जगदीश्वरः आमन्त्र्य कृष्णतनयं तत्रैवान्तरधीयत। साम्बोऽपि स्तवराजेन स्तुत्वा सप्ताश्ववाहनः पूतात्मा नीरुजः श्रीमान् तस्माद् रोगाद् विमुक्तवान्। विकर्तन विवस्वान् मार्तण्ड भास्कर रविः लोकप्रकाशकः श्रीमान् लोकचक्षुः ग्रहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपनतापनशुचि सप्ताश्ववाहन गभस्तिहस्तब्रह्मा सर्वदेव नमस्कृत। अस्य श्री भगवत्सूर्यस्तोत्रमहामन्त्रस्य अगस्त्य ऋषिः, अनुष्टुप् छन्दः, श्रीसूर्यनारायणो देवता, सूं बीजा, ह्रीं शक्तिः, यं कीलक, सूर्यप्रसादसिद्ध्यर्थे जपे विनियोगः। आदित्याय अङ्गुष्ठाभ्यां नमः, अकार्य तर्जनीभ्यां नमः, दिवाकराय मध्यमाभ्यां नमः, प्रभाकराय अनामिकाभ्यां नमः, सहस्रकिरणाय कनिष्ठिकाभ्यां नमः, मार्तण्डाय करतलकरपृष्ठाभ्यां नमः, आदित्याय हृदयाय नमः, अर्काय शिरसे स्वाहा, दिवाकराय शिखायै वखट्, प्रभाकराय कवचाय हुं, सहस्रकिरणाय नेत्रत्रयाय वौखट्, मार्तण्डाय अस्त्राय फट्। भूर्भुवः स्वरोमिति दिग्बन्धः। ध्यानं ध्याये सूर्यमनन्तशक्तिकिरणं तेजोमयं भास्वरं भक्तानाम् अभयप्रदं दिनकरं ज्योतिर्मयं शङ्करम् आदित्यं जगदीशमच्युतमजं त्रैलोक्यचूडामणिं भक्ताभीष्टवरप्रदं दिनमणिं मार्तण्डमाद्यं शुभम्। ब्रह्मा विष्णुश्च रुद्रश्च ईश्वरश्च सदाशिवः। पञ्चब्रह्ममयाकाराः येन जाता नमामि तम्। कालात्मा सर्वभूतात्मा वेदात्मा विश्वतोमुखः। जन्ममृत्युजराव्याधि संसारभयनाशनः। ब्रह्मस्वरूप उदये मध्याह्ने तु सदाशिवः। अस्तकाले स्वयं विष्णुस्त्रयीमूर्तिर्दिवाकरः। एकचक्रो रथो यस्य दिव्यः कनकभूषितः। सोऽयं भवतु नः प्रीतः पद्महस्तो दिवाकरः। सकलेशाय सूर्याय सर्वज्ञाय नमो नमः। क्षयापस्मारगुल्मादि व्याधिहन्त्रे नमो नमः। सर्वज्वरहरं चैव सर्वरोगनिवारणं। स्तोत्रमेतच्छिवप्रोक्तं सर्वसिद्धिकरं परं। सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः। तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः। पञ्चमं तु सहस्रांशु षष्ठं त्रैलोक्यलोचनः। सप्तमं हरिदश्वश्च अष्टमं च विभावसुः। नवमं दिनकरं प्रोक्तो दशमं द्वादशात्मकः। एकादशं त्रयोमूर्तिः द्वादशं सूर्य एव च। श्रीसूर्यदेवार्पणमस्तु। ॐ रथस्थं चिन्तयेद्भानुं द्विभुजं रक्तवाससे। दाडिमी पुष्पसङ्काशं पद्मादिभिः अलङ्कृताम्। ॐ विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः। लोकप्रकाशकः श्रीमान् लोकचक्षुग्रहेश्वरः। लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः। तपनः तापनः चैव शुचिः सप्ताश्ववाहनः। गभस्तिहस्तो ब्रध्नश्च सर्वदेव नमस्कृतः। 21 इत्येष स्तव इष्टः सदा मम। श्रीः आरोग्यकरः चैव धनवृद्धियशस्करः। स्तवराज इति ख्यातः त्रिषु लोकेषु विश्रुतः। यः एतेन महाबाहो द्वे सन्ध्ये स्तिमितोदये स्तौति मां प्रणतो भूत्वा सर्वपापैः प्रमुच्यते। कायिकं वाचिकं चैव मानसं यच्च दुष्कृतम् एकजप्येन तत्सर्वं प्रणश्यति ममाग्रतः। एकजप्यश्च होमश्च सन्ध्योपासनमेव च बलिमन्त्रोऽर्घ्यमन्त्रश्च धूपमन्त्रस्तथैव च। अन्नप्रदाने स्नाने च प्रणिपातिप्रदक्षिणे पूजितोऽयं महामन्त्रः सर्वव्याधिहरः शुभः। एवम् उक्त्वा तु भगवान् भास्करो जगदीश्वरः। आमन्त्र्य कृष्णतनयं तत्रैवान्तरधीयत। साम्बोऽपि स्तवराजेन स्तुत्वा सप्ताश्ववाहनः। पूतात्मा नीरुजः श्रीमान् तस्माद् रोगाद् विमुक्तवान्। विकर्तन विवस्वान् मार्तण्ड भास्कर रविः। लोकप्रकाशकः श्रीमान् लोकचक्षुः ग्रहेश्वरः। लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः। तपन तापन शुचि। सप्ताश्ववाहन गभस्तिहस्त ब्रह्मा सर्वदेव नमस्कृत। अस्य श्री भगवत्सूर्यस्तोत्रमहामन्त्रस्य अगस्त्य ऋषिः अनुष्टुप् छन्दः श्रीसूर्यनारायणो देवता सूं बीजा ह्रीं शक्तिः यं कीलकं सूर्यप्रसादसिद्ध्यर्थे जपे विनियोगः। आदित्याय अङ्गुष्ठाभ्यां नमः। अकार्य तर्जनीभ्यां नमः। दिवाकराय मध्यमाभ्यां नमः। प्रभाकराय अनामिकाभ्यां नमः। सहस्रकिरणाय कनिष्ठिकाभ्यां नमः। मार्तण्डाय करतलकरपृष्ठाभ्यां नमः। आदित्याय हृदयाय नमः। अर्काय शिरसे स्वाहा। दिवाकराय शिखायै वखट्। प्रभाकराय कवचाय हुं। सहस्रकिरणाय नेत्रत्रयाय वौखट्। मार्तण्डाय अस्त्राय फट्। भूर्भुवः स्वरोमिति दिग्बन्धः। ध्यानं ध्याये सूर्यमनन्तशक्तिकिरणं तेजोमयं भास्वरं भक्तानाम् अभयप्रदं दिनकरं ज्योतिर्मयं शङ्करम् आदित्यं जगदीशमच्युतमजं त्रैलोक्यचूडामणिं भक्ताभीष्टवरप्रदं दिनमणिं मार्तण्डमाद्यं शुभं। ब्रह्मा विष्णुश्च रुद्रश्च ईश्वरश्च सदाशिवः पञ्चब्रह्ममयाकाराः येन जाता नमामि तं। कालात्मा सर्वभूतात्मा वेदात्मा विश्वतोमुखः जन्ममृत्युजराव्याधि संसारभयनाशनः। ब्रह्मस्वरूप उदये मध्याह्ने तु सदाशिवः अस्तकाले स्वयं विष्णुस्त्रयीमूर्तिर्दिवाकरः। एकचक्रो रथो यस्य दिव्यः कनकभूषितः सोऽयं भवतु नः प्रीतः पद्महस्तो दिवाकरः। सकलेशाय सूर्याय सर्वज्ञाय नमो नमः। क्षयापस्मारगुल्मादि व्याधिहन्त्रे नमो नमः। सर्वज्वरहरं चैव सर्वरोगनिवारणं स्तोत्रमेतच्छिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पञ्चमं तु सहस्रांशु षष्ठं त्रैलोक्यलोचनः सप्तमं हरिदश्वश्च अष्टमं च विभावसुः। नवमं दिनकरं प्रोक्तो दशमं द्वादशात्मकः एकादशं त्रयोमूर्तिः द्वादशं सूर्य एव च। श्रीसूर्यदेवार्पणमस्तु। ॐ रथस्थं चिन्तयेद्भानुं द्विभुजं रक्तवाससे दाडिमी पुष्पसङ्कासं पद्मादिभिः अलङ्कृताम्। ॐ विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुग्रहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपनः तापनः चैव शुचिः सप्ताश्ववाहनः गभस्तिहस्तो ब्रध्नश्च सर्वदेव नमस्कृतः। 21 इत्येष स्तव इष्टः सदा मम। श्रीः आरोग्यकरः चैव धनवृद्धियशस्करः स्तवराज इति ख्यातः। त्रिषु लोकेषु विस्तृतः। यः एतेन महाबाहो द्वे सन्ध्ये स्तिमितोदये स्तौति मां प्रणतो भूत्वा सर्वपापैः प्रमुच्यते। कायिकं वाचिकं चैव मानसं यच्च दुष्कृतम् एकजप्येन तत्सर्वं प्रणश्यति ममाग्रतः। एकजप्यश्च होमश्च सन्ध्योपासनमेव च बलिमन्त्रोऽर्घ्यमन्त्रश्च धूपमन्त्रस्तथैव च अन्नप्रदाने स्नाने च प्रणिपाति प्रदक्षिणे पूजितोऽयं महामन्त्रः सर्वव्याधिहरः शुभः। एवम् उक्त्वा तु भगवान् भास्करो जगदीश्वरः आमन्त्र्य कृष्णतनयं तत्रैवान्तरधीयत। साम्बोऽपि स्तवराजेन स्तुत्वा सप्ताश्ववाहनः पूतात्मा नीरुजः श्रीमान् तस्माद् रोगाद् विमुक्तवान्। विकर्तन विवस्वान् मार्तण्डभास्कर रविः लोकप्रकाशकः श्रीमान् लोकचक्षुः ग्रहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन तापन शुचि सप्ताश्ववाहन गभस्तिहस्त ब्रह्मा सर्वदेव नमस्कृत। अस्य श्री भगवत्सूर्यस्तोत्रमहामन्त्रस्य अगस्त्य ऋषिः, अनुष्टुप् छन्दः, श्रीसूर्यनारायणो देवता, सूं बीज, ह्रीं शक्तिः, यं कीलकं, सूर्यप्रसादसिद्ध्यर्थे जपे विनियोगः। आदित्याय अङ्गुष्ठाभ्यां नमः। अकार्य तर्जनीभ्यां नमः। दिवाकराय मध्यमाभ्यां नमः। प्रभाकराय अनामिकाभ्यां नमः। सहस्रकिरणाय कनिष्ठिकाभ्यां नमः। मार्तण्डाय करतलकरपृष्ठाभ्यां नमः। आदित्याय हृदयाय नमः। अर्काय शिरसे स्वाहा। दिवाकराय शिखायै वखट्। प्रभाकराय कवचाय हुं। सहस्रकिरणाय नेत्रत्रयाय वौखट्। मार्तण्डाय अस्त्राय फट्। भूर्भुवः स्वरोमिति दिग्बन्धः। ध्यानं। ध्याये सूर्यमनन्तशक्तिकिरणं तेजोमयं भास्वरं भक्तानाम् अभयप्रदं दिनकरं ज्योतिर्मयं शङ्करम् आदित्यं जगदीशमच्युतमजं त्रैलोक्यचूडामणिं भक्ताभीष्टवरप्रदं दिनमणिं मार्तण्डमाद्यं शुभं। ब्रह्मा विष्णुश्च रुद्रश्च ईश्वरश्च सदाशिवः पञ्चब्रह्ममयाकाराः येन जाता नमामि तं। कालात्मा सर्वभूतात्मा वेदात्मा विश्वतोमुखः जन्ममृत्युजराव्याधि संसारभयनाशनः। ब्रह्मस्वरूप उदये मध्याह्ने तु सदाशिवः अस्तकाले स्वयं विष्णुस्त्रयीमूर्तिर्दिवाकरः। एकचक्रो रथो यस्य दिव्यः कनकभूषितः सोऽयं भवतु नः प्रीतः पद्महस्तो दिवाकरः। सकलेशाय सूर्याय सर्वज्ञाय नमो नमः। क्षयापस्मारगुल्मादि व्याधिहन्त्रे नमो नमः। सर्वज्वरहरं चैव सर्वरोगनिवारणं स्तोत्रमेतच्छिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। आदित्यः प्रथमं नाम। द्वितीयं तु दिवाकरः, तृतीयं भास्करः प्रोक्तं, चतुर्थं तु प्रभाकरः, पञ्चमं तु सहस्रांशु, षष्ठं त्रैलोक्यलोचनः, सप्तमं हरिदश्वश्च, अष्टमं च विभावसुः, नवमं दिनकरं प्रोक्तो, दशमं द्वादशात्मकः, एकादशं त्रयोमूर्तिः, द्वादशं सूर्य एव च। श्रीसूर्यदेवार्पणमस्तु। ॐ रथस्थं चिन्तयेद्भानुं, द्विभुजं रक्तवाससे, दाडिमी पुष्पसङ्काशं, पद्मादिभिः अलङ्कृताम्। ॐ विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः, लोकप्रकाशकः श्रीमान् लोकचक्षुग्रहेश्वरः, लोकसाक्षी त्रिलोकेशः, कर्ता हर्ता तमिस्रः, तपनः तापनः चैव, शुचिः सप्ताश्ववाहनः, गभस्तिहस्तो ब्रध्नश्च सर्वदेव नमस्कृतः। 21 इत्येष स्तव इष्टः सदा मम। श्रीः आरोग्यकरः चैव धनवृद्धियशस्करः, स्तवराज इति ख्यातः त्रिषु लोकेषु विश्रुतः। यः एतेन महाबाहो द्वे सन्ध्ये स्तिमितोदये स्तौति मां प्रणतो भूत्वा सर्वपापैः प्रमुच्यते। कायिकं वाचिकं चैव मानसं यच्च दुष्कृतम्, एकजप्येन तत्सर्वं प्रणश्यति ममाग्रतः। एकजप्यश्च होमश्च सन्ध्योपासनमेव च, बलिमन्त्रोऽर्घ्यमन्त्रश्च धूपमन्त्रस्तथैव च, अन्नप्रदाने स्नाने च प्रणिपातिप्रदक्षिणे पूजितोऽयं महामन्त्रः सर्वव्याधिहरः शुभः। एवम् उक्त्वा तु भगवान् भास्करो जगदीश्वरः आमन्त्र्य कृष्णतनयं तत्रैवान्तरधीयत। साम्बोऽपि स्तवराजेन स्तुत्वा सप्ताश्ववाहनः पूतात्मा नीरुजः श्रीमान् तस्माद् रोगाद् विमुक्तवान्। विकर्तन विवस्वान् मार्तण्ड भास्कर रविः, लोकप्रकाशकः श्रीमान् लोकचक्षुः ग्रहेश्वरः, लोकसाक्षी त्रिलोकेशः, कर्ता हर्ता तमिस्रः, तपन तापन शुचि सप्ताश्ववाहन, गभस्तिहस्त ब्रह्मा सर्वदेव नमस्कृत। अस्य श्री भगवत्सूर्यस्तोत्रमहामन्त्रस्य अगस्त्य ऋषिः, अनुष्टुप् छन्दः, श्रीसूर्यनारायणो देवता, सूं बीजं, ह्रीं शक्तिः, यं कीलकं, सूर्यप्रसादसिद्ध्यर्थे जपे विनियोगः। आदित्याय अङ्गुष्ठाभ्यां नमः। अकार्य तर्जनीभ्यां नमः। दिवाकराय मध्यमाभ्यां नमः। प्रभाकराय अनामिकाभ्यां नमः। सहस्रकिरणाय कनिष्ठिकाभ्यां नमः। मार्तण्डाय करतलकरपृष्ठाभ्यां नमः। आदित्याय हृदयाय नमः। अर्काय शिरसे स्वाहा। दिवाकराय शिखायै वखट्। प्रभाकराय कवचाय हुं। सहस्रकिरणाय नेत्रत्रयाय वौखट्। मार्तण्डाय अस्त्राय फट्। भूर्भुवः स्वरोमिति दिग्बन्धः। ध्यानं। ध्याये सूर्यमनन्तशक्तिकिरणं। तेजोमयं भास्वरं भक्तानाम् अभयप्रदं दिनकरं ज्योतिर्मयं शङ्करम् आदित्यं जगदीशमच्युतमजं त्रैलोक्यचूडामणिं भक्ताभीष्टवरप्रदं दिनमणिं मार्तण्डमाद्यं शुभं। ब्रह्मा विष्णुश्च रुद्रश्च ईश्वरश्च सदाशिवः पञ्चब्रह्ममयाकाराः येन जाता नमामि तं। कालात्मा सर्वभूतात्मा वेदात्मा विश्वतोमुखः जन्ममृत्युजराव्याधि संसारभयनाशनः। ब्रह्मस्वरूप उदये मध्याह्ने तु सदाशिवः अस्तकाले स्वयं विष्णुस्त्रयीमूर्तिर्दिवाकरः। एकचक्रो रथो यस्य दिव्यः कनकभूषितः सोऽयं भवतु नः प्रीतः पद्महस्तो दिवाकरः। सकलेशाय सूर्याय सर्वज्ञाय नमो नमः। क्षयापस्मारगुल्मादि व्याधिहन्त्रे नमो नमः। सर्वज्वरहरं चैव सर्वरोगनिवारणं स्तोत्रमेतच्छिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पञ्चमं तु सहस्रांशु षष्ठं त्रैलोक्यलोचनः सप्तमं हरिदश्वश्च अष्टमं च विभावसुः। नवमं दिनकरं प्रोक्तो दशमं द्वादशात्मकः एकादशं त्रयोमूर्तिः द्वादशं सूर्य एव च। श्रीसूर्यदेवार्पणमस्तु। ॐ रथस्थं चिन्तयेद्भानुं द्विभुजं रक्तवाससे दाडिमी पुष्पसङ्कासं पद्मादिभिः अलङ्कृताम्। ॐ विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुग्रहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपनः तापनः चैव शुचिः सप्ताश्ववाहनः गभस्तिहस्तो ब्रध्नश्च सर्वदेव नमस्कृतः। 21 इत्येष स्तव इष्टः सदा मम। श्रीः आरोग्यकरः चैव धनवृद्धियशस्करः स्तवराज इति ख्यातः त्रिषु लोकेषु विस्तृतः। यः एतेन महाबाहो द्वे सन्ध्ये स्तिमितोदये स्तौति मां प्रणतो भूत्वा सर्वपापैः प्रमुच्यते। कायिकं वाचिकं चैव मानसं यच्च दुष्कृतम् एकजप्येन तत्सर्वं प्रणश्यति ममाग्रतः। एकजप्यश्च होमश्च सन्ध्योपासनमेव च बलिमन्त्रोऽर्घ्यमन्त्रश्च धूपमन्त्रस्तथैव च अन्नप्रदाने स्नाने च प्रणिपाति प्रदक्षिणे पूजितोऽयं महामन्त्रः सर्वव्याधिहरः शुभः। एवम् उक्त्वा तु भगवान् भास्करो जगदीश्वरः आमन्त्र्य कृष्णतनयं तत्रैवान्तरधीयत। साम्बोऽपि स्तवराजेन स्तुत्वा सप्ताश्ववाहनः पूतात्मा नीरुजः श्रीमान् तस्माद् रोगाद् विमुक्तवान्। विकर्तन विवस्वान् मार्तण्ड भास्कर रविः लोकप्रकाशकः श्रीमान् लोकचक्षुः ग्रहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन तापन शुचि सप्ताश्ववाहन गभस्तिहस्त ब्रह्मा सर्वदेव नमस्कृत। अस्य श्री भगवत्सूर्यस्तोत्रमहामन्त्रस्य अगस्त्य ऋषिः, अनुष्टुप् छन्दः, श्रीसूर्यनारायणो देवता, सूं बीज, ह्रीं शक्तिः, यं कीलक, सूर्यप्रसादसिद्ध्यर्थे जपे विनियोगः। आदित्याय अङ्गुष्ठाभ्यां नमः। अकार्य तर्जनीभ्यां नमः। दिवाकराय मध्यमाभ्यां नमः। प्रभाकराय अनामिकाभ्यां नमः। सहस्रकिरणाय कनिष्ठिकाभ्यां नमः। मार्तण्डाय करतलकरपृष्ठाभ्यां नमः। आदित्याय हृदयाय नमः। अर्काय शिरसे स्वाहा। दिवाकराय शिखायै वखट्। प्रभाकराय कवचाय हुं। सहस्रकिरणाय नेत्रत्रयाय वौखट्। मार्तण्डाय अस्त्राय फट्। भूर्भुवः स्वरोमिति दिग्बन्धः। ध्यान। ध्याये सूर्यमनन्तशक्तिकिरणं तेजोमयं भास्वरं भक्तानाम् अभयप्रदं दिनकरं ज्योतिर्मयं शङ्करम् आदित्यं जगदीशमच्युतमजं त्रैलोक्यचूडामणिं भक्ताभीष्टवरप्रदं दिनमणिं मार्तण्डमाद्यं शुभं। ब्रह्मा विष्णुश्च रुद्रश्च ईश्वरश्च सदाशिवः पञ्चब्रह्ममयाकाराः येन जाता नमामि तं। कालात्मा सर्वभूतात्मा वेदात्मा विश्वतोमुखः जन्ममृत्युजराव्याधि संसारभयनाशनः। ब्रह्मस्वरूप उदये मध्याह्ने तु सदाशिवः अस्तकाले स्वयं विष्णुस्त्रयीमूर्तिर्दिवाकरः। एकचक्रो रथो यस्य दिव्यः कनकभूषितः सोऽयं भवतु नः प्रीतः पद्महस्तो दिवाकरः। सकलेशाय सूर्याय सर्वज्ञाय नमो नमः। क्षयापस्मारगुल्मादि व्याधिहन्त्रे नमो नमः। सर्वज्वरहरं चैव सर्वरोगनिवारणं स्तोत्रमेतच्छिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। आदित्यः प्रथमं नाम, द्वितीयं तु दिवाकरः, तृतीयं भास्करः प्रोक्तं, चतुर्थं तु प्रभाकरः, पञ्चमं तु सहस्रांशु, षष्ठं त्रैलोक्यलोचनः, सप्तमं हरिदश्वश्च अष्टमं च विभावसुः। नवमं दिनकरं प्रोक्तो दशमं द्वादशात्मकः। एकादशं त्रयोमूर्तिः द्वादशं सूर्य एव च। श्रीसूर्यदेवार्पणमस्तु। ॐ रथस्थं चिन्तयेद्भानुं द्विभुजं रक्तवाससे दाडिमी पुष्पसङ्काशं पद्मादिभिः अलङ्कृताम्। ॐ विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुग्रहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपनः तापनः चैव शुचिः सप्ताश्ववाहनः। गभस्तिहस्तो ब्रध्नश्च सर्वदेव नमस्कृतः। 21 इत्येष स्तव इष्टः सदा मम। श्रीः आरोग्यकरः चैव धनवृद्धियशस्करः। स्तवराज इति ख्यातः त्रिषु लोकेषु विश्रुतः। यः एतेन महाबाहो द्वे सन्ध्ये स्तिमितोदये स्तौति मां प्रणतो भूत्वा सर्वपापैः प्रमुच्यते। कायिकं वाचिकं चैव मानसं यच्च दुष्कृतम् एकजप्येन तत्सर्वं प्रणश्यति ममाग्रतः। एकजप्यश्च होमश्च सन्ध्योपासनमेव च बलिमन्त्रोऽर्घ्यमन्त्रश्च धूपमन्त्रस्तथैव च अन्नप्रदाने स्नाने च प्रणिपातिप्रदक्षिणे पूजितोऽयं महामन्त्रः सर्वव्याधिहरः शुभः। एवम् उक्त्वा तु भगवान् भास्करो जगदीश्वरः आमन्त्र्य कृष्णतनयं तत्रैवान्तरधीयत। साम्बोऽपि स्तवराजेन स्तुत्वा सप्ताश्ववाहनः पूतात्मा नीरुजः श्रीमान् तस्माद् रोगाद् विमुक्तवान्। विकर्तन विवस्वान् मार्तण्डभास्कर रविः लोकप्रकाशकः श्रीमान् लोकचक्षुः ग्रहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः। तपन तापन शुचि सप्ताश्ववाहन गभस्तिहस्त ब्रह्मा सर्वदेव नमस्कृत। अस्य श्री भगवत्सूर्यस्तोत्रमहामन्त्रस्य अगस्त्य ऋषिः, अनुष्टुप् छन्दः, श्रीसूर्यनारायणो देवता, सूं बीजं, ह्रीं शक्तिः, यं कीलकं, सूर्यप्रसादसिद्ध्यर्थे जपे विनियोगः। आदित्याय अङ्गुष्ठाभ्यां नमः। अकार्य तर्जनीभ्यां नमः। दिवाकराय मध्यमाभ्यां नमः। प्रभाकराय अनामिकाभ्यां नमः। सहस्रकिरणाय कनिष्ठिकाभ्यां नमः। मार्तण्डाय करतलकरपृष्ठाभ्यां नमः। आदित्याय हृदयाय नमः। अर्काय शिरसे स्वाहा। दिवाकराय शिखायै वखट्। प्रभाकराय कवचाय हुं। सहस्रकिरणाय नेत्रत्रयाय वौखट्। मार्तण्डाय अस्त्राय फट्। भूर्भुवः स्वरोमिति दिग्बन्धः। ध्यानं। ध्याये सूर्यमनन्तशक्तिकिरणं तेजोमयं भास्वरं भक्तानाम् अभयप्रदं दिनकरं ज्योतिर्मयं शङ्करम् आदित्यं जगदीशमच्युतमजं त्रैलोक्यचूडामणिं भक्ताभीष्टवरप्रदं दिनमणिं मार्तण्डमाद्यं शुभं। ब्रह्मा विष्णुश्च रुद्रश्च ईश्वरश्च सदाशिवः पञ्चब्रह्ममयाकाराः येन जाता नमामि तं। कालात्मा सर्वभूतात्मा वेदात्मा विश्वतोमुखः जन्ममृत्युजराव्याधि संसारभयनाशनः। ब्रह्मस्वरूप उदये मध्याह्ने तु सदाशिवः अस्तकाले स्वयं विष्णुस्त्रयीमूर्तिर्दिवाकरः। एकचक्रो रथो यस्य दिव्यः कनकभूषितः सोऽयं भवतु नः प्रीतः पद्महस्तो दिवाकरः। सकलेशाय सूर्याय सर्वज्ञाय नमो नमः। क्षयापस्मारगुल्मादि। व्याधिहन्त्रे नमो नमः। सर्वज्वरहरं चैव सर्वरोगनिवारणं स्तोत्रमेतच्छिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। आदित्यः प्रथमं नाम, द्वितीयं तु दिवाकरः, तृतीयं भास्करः प्रोक्तं, चतुर्थं तु प्रभाकरः, पञ्चमं तु सहस्रांशु, षष्ठं त्रैलोक्यलोचनः, सप्तमं हरिदश्वश्च, अष्टमं च विभावसुः। नवमं दिनकरं प्रोक्तो दशमं द्वादशात्मकः, एकादशं त्रयोमूर्तिः, द्वादशं सूर्य एव च। श्रीसूर्यदेवार्पणमस्तु। ॐ रथस्थं चिन्तयेद्भानुं द्विभुजं रक्तवाससे दाडिमी पुष्पसङ्काशं पद्मादिभिः अलङ्कृताम्। ॐ विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुग्रहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपनः तापनः चैव शुचिः सप्ताश्ववाहनः गभस्तिहस्तो ब्रध्नश्च सर्वदेव नमस्कृतः। 21 इत्येष स्तव इष्टः सदा मम। श्रीः आरोग्यकरः चैव धनवृद्धियशस्करः स्तवराज इति ख्यातः त्रिषु लोकेषु विश्रुतः। यः एतेन महाबाहो द्वे सन्ध्ये स्तिमितोदये स्तौति मां प्रणतो भूत्वा सर्वपापैः प्रमुच्यते। कायिकं वाचिकं चैव मानसं यच्च दुष्कृतम् एकजप्येन तत्सर्वं प्रणश्यति ममाग्रतः। एकजप्यश्च होमश्च सन्ध्योपासनमेव च बलिमन्त्रोऽर्घ्यमन्त्रश्च धूपमन्त्रस्तथैव च अन्नप्रदाने स्नाने च प्रणिपाति प्रदक्षिणे पूजितोऽयं महामन्त्रः सर्वव्याधिहरः शुभः। एवम् उक्त्वा तु भगवान् भास्करो जगदीश्वरः आमन्त्र्य कृष्णतनयं तत्रैवान्तरधीयत। साम्बोऽपि स्तवराजेन स्तुत्वा सप्ताश्ववाहनः पूतात्मा नीरुजः श्रीमान् तस्माद् रोगाद् विमुक्तवान्। विकर्तन विवस्वान् मार्तण्ड भास्कर रविः लोकप्रकाशकः श्रीमान् लोकचक्षुः ग्रहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन तापन शुचि सप्ताश्ववाहन गभस्तिहस्त ब्रह्मा सर्वदेव नमस्कृत। अस्य श्री भगवत्सूर्यस्तोत्रमहामन्त्रस्य अगस्त्य ऋषिः, अनुष्टुप् छन्दः, श्रीसूर्यनारायणो देवता, सूं बीज, ह्रीं शक्तिः, यं कीलकं, सूर्यप्रसादसिद्ध्यर्थे जपे विनियोगः। आदित्याय अङ्गुष्ठाभ्यां नमः, अकार्य तर्जनीभ्यां नमः, दिवाकराय मध्यमाभ्यां नमः, प्रभाकराय अनामिकाभ्यां नमः, सहस्रकिरणाय कनिष्ठिकाभ्यां नमः, मार्तण्डाय करतलकरपृष्ठाभ्यां नमः, आदित्याय हृदयाय नमः, अर्काय शिरसे स्वाहा। दिवाकराय शिखायै वखट् प्रभाकराय कवचाय हुं सहस्रकिरणाय नेत्रत्रयाय वौखट् मार्तण्डाय अस्त्राय फट् भूर्भुवः स्वरोमिति दिग्बन्धः। ध्यानं ध्याये सूर्यमनन्तशक्तिकिरणं तेजोमयं भास्वरं भक्तानाम् अभयप्रदं दिनकरं ज्योतिर्मयं शङ्करम् आदित्यं जगदीशमच्युतमजं त्रैलोक्यचूडामणिं भक्ताभीष्टवरप्रदं दिनमणिं मार्तण्डमाद्यं शुभं। ब्रह्मा विष्णुश्च रुद्रश्च ईश्वरश्च सदाशिवः पञ्चब्रह्ममयाकाराः येन जाता नमामि तं। कालात्मा सर्वभूतात्मा वेदात्मा विश्वतोमुखः जन्ममृत्युजराव्याधि संसारभयनाशनः। ब्रह्मस्वरूप उदये मध्याह्ने तु सदाशिवः अस्तकाले स्वयं विष्णुस्त्रयीमूर्तिर्दिवाकरः। एकचक्रो रथो यस्य दिव्यः कनकभूषितः सोऽयं भवतु नः प्रीतः पद्महस्तो दिवाकरः। सकलेशाय सूर्याय सर्वज्ञाय नमो नमः। क्षयापस्मारगुल्मादि व्याधिहन्त्रे नमो नमः। सर्वज्वरहरं चैव सर्वरोगनिवारणं स्तोत्रमेतच्छिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पञ्चमं तु सहस्रांशु षष्ठं त्रैलोक्यलोचनः सप्तमं हरिदश्वश्च अष्टमं च विभावसुः। नवमं दिनकरं प्रोक्तो दशमं द्वादशात्मकः एकादशं त्रयोमूर्तिः द्वादशं सूर्य एव च। श्रीसूर्यदेवार्पणमस्तु।